श्रीपरांकुशनाथयामनोहिनीश्वर प्रवृत्तिनामतानुसारेण बालबोधनार्थं वेदान्तानुसारिणीयदीर्घक्रमदीपिकाख्या शारीरकपरिभाषा महाचार्यकृपावलम्बिना मया यथा वैसंग्रहेण प्रकाश्यते सर्वं पदार्थजातं प्रमाणप्रमेयभेदेन भिन्नं प्रमाणानि त्रीण्येव प्रमेयं द्विविधं कैवल्यपरो मोक्षपरश्चेति मोक्षपरो द्विविधः भक्तः प्रपन्नश्चेति प्रपन्नश्च द्विविधः एकान्ति परमैकान्ति चेति परमैकान्ति द्विविधः ईश्वरः पञ्चधा परव्योगविभवान्तर्याम्यचापदारभेदा परे एकधा व्योगस्य दुर्धा वासुदेव संघर्षणं प्रद्युम्ना निरुद्धभेदात् केशवादि व्योहान्तर्मत्रये वान्तर भवति मन्मथादयो विभवाः पुनरनन्ताः अन्तर्यामि प्रतिशीलैकमस्तिपः उद्देशः लक्षणं परीक्षा चेति ग्रंथस्य त्रिविधः प्रवृत्तिक्रमः तत्र उद्देशः अभवत् नाम्ना प्रतिपाद्यमानानां वस्तूनां पदार्थानां संकीर्तनं जातं प्रमाणप्रमेयभेदादित्यारभ्य अद्रव्यं दशधैव इत्येतावत्पर्यन्ते ग्रन्थे सद्यः उद्दिष्टानाम् असाधारणधर्मकथनं लक्षणं द्वितीयः प्रक्रमः प्रमाणम् इत्यारभ्य अद्रव्यमध्ये यत् दशमं शक्तिः इत्येव शक्तिसंयोगशक्तिः इत्येवं रूपेण विद्यमानं वर्तते तावत्पर्यन्तानां च सर्वेषाम् उद्दिष्टानां पदार्थानां असाधारणधर्मकथनं तदेव लक्षणं लक्षणं तु असाधारणधर्मः तर्हि तल्लक्षणं कथं भवति लक्षणस्य केचन दोषाः भवन्ति चेत् तादृशदोषनिवृत्तिपूर्वकं खलु लक्षणं आरचनीयम् अथवा दोषरहितत्वेनैव खलु प्रत्येकस्य पदार्थस्य असाधारणधर्मग्रहणं कर्तव्यम् अतः लक्षणस्य दोषविषयकं निरूपणम् इदानीम् आरभते लक्षणस्य त्रीणि दूषणानि
एवं वा तत्पूर्वं साधारणतः आपाततः प्रत्येकस्य लक्षणम् उक्त्वा ततश्च लक्षण दोषविषयकं निरूपणं तदानीं च निर्दुष्टं लक्षणं सिद्धं कर्तुं शक्नुमः तदनुगुणञ्च अवगन्तुमपि शक्नुमः अतः अग्रे उद्दिष्टानां लक्षणपरीक्षे क्रियते वस्तुसङ्कीर्तनं येषां पदार्थानाम् अभवत् तेषां पदार्थानाम् असाधारणधर्मकथनम् एवञ्च लक्षणमिदं सम्भवति वा न वा इत्याकारिका च परीक्षा एतदुभयमवशिष्टं पूर्वं लक्षणं ततश्च परीक्षा परीक्षायाः प्राक् लक्षणदोषनिरूपणम् असाधारणधर्मकथनमपि प्रत्येकस्य प्रोक्तस्य पदार्थस्य वस्तुनः अन्यून अनतिरिक्तत्वेन रूपेण लक्षणम् असाधारणधर्मः लक्ष्ये सर्वत्रापि भवेत् अलक्ष्ये कुत्रापि कदापि प्रवृत्तमपि न भवेत् तथा उपपादनं तदानीमेव असाधारणधर्मः भवति अतः उद्दिष्टानां लक्षणपरीक्षे क्रियेते इति प्रतिज्ञाय अग्रे लक्षणस्य आरम्भं करोति पदार्थाः प्रमाणप्रमेयभेदेन द्विधा भिन्नम् इत्युक्तम् तर्हि प्रमाणप्रमेयभेदेन इत्युक्तं चेत् किन्नाम प्रमाणं किन्नाम प्रमेयम् इति जिज्ञासायां चर्चां तस्य असाधारणधर्मनिरूपणं करोति प्रमाणं नाम प्रमाकरणं प्रमाकरणत्वं प्रमाणस्य लक्षणं प्रमा नाम यथार्थज्ञानम् प्रकर्षेण मीयते इति प्रमा प्रकर्षेण सम्यक् परिपूर्णरूपेण इदमित्थन्त्वेन रूपेण मीयते ज्ञायते इति प्रमा तदेव यथार्थज्ञानं घटत्ववत्त्वेन रूपेण घटस्य ज्ञानं पुस्तकत्ववत्त्वरूपेण पुस्तकस्य ज्ञानं यथार्थज्ञानं रजतं दृष्ट्वा रजतत्ववदिदं रजतम् इति ज्ञानं प्रमा नाम यथार्थज्ञानं तादृशप्रमायाः यथार्थज्ञानस्य कृते नाम इदं रजतम् इत्याकारकयथार्थज्ञानस्य कृते यत् करणम् असाधारणं कारणं तत् प्रमाणम् इत्यर्थः इदं रजतं इत्याकारकप्रत्यक्षात्मकयथार्थज्ञानं प्रति चक्षुरिन्द्रियम् असाधारणं कारणम् अतः चक्षुरिन्द्रियं प्रमाणं तदेव प्रत्यक्षम् इत्युच्यते मधुरपदार्थे माधुर्यविशिष्टमिदम् एतादृशं किञ्चित् मधुरं तत्त्वं नान्कटाय इति यत् ज्ञानं भवति तादृशप्रमात्मकमधुरभक्षणविषयकयथार्थज्ञानं प्रति यत् असाधारणं कारणं जिह्वा रसनेन्द्रियं तत् रसनेन्द्रियं तादृशयथार्थज्ञानं प्रति प्रमाणम् इत्यर्थः कुत्रचित् श्रोत्रेन्द्रियं कुत्रचित् त्वगेन्द्रियं कुत्रचित् मनोरूपम् अन्तरिन्द्रियम् आत्मसाक्षात्कारविषये यथार्थज्ञानविषये प्रमाणं भवति करणं भवति अतः तत् प्रमाणम् इत्यर्थः तदेव उक्तमत्र प्रमाकरणं प्रमाणं त
तत्र लक्ष्यलक्षणपरिचयं यच्छति। प्रमाकरणत्वं प्रमाणस्य लक्षणं, लक्षणं तु प्रमाकरणत्वं, लक्ष्यं प्रमाणं, प्रमाणस्य लक्षणमिदं। अतः प्रमाणं लक्ष्यं नाम प्रत्यक्षादीनि प्रमाणानि चक्षुरादीनि इत्यर्थः। तस्य लक्षणं किमिति चेत् प्रमाकरणत्वं, प्रमाणं लक्ष्यं प्रमाकरणत्वं लक्षणं। प्रमाणं लक्ष्यं प्रमाकरणत्वं लक्षणं, लक्ष्ये लक्ष्यं प्रमाणं, लक्ष्यत्वं तस्मिन्नस्ति। यथा घटे घटत्वं तर्हि लक्ष्यम् इत्येवं रूपेण यथा ग्रहणं क्रियते तदानीं लक्ष्यत्वं धर्मः, लक्ष्यता इति वा वक्तुं शक्यते स्त्रीलिङ्गे। प्रमाकरणत्वं लक्षणं, तत्र लक्षणत्वं धर्मः, लक्षणता इत्यर्थः। एकं लक्ष्यम् अपरं लक्षणं, लक्ष्यलक्षणयोः विद्यमानः सम्बन्धः लक्ष्यलक्षणभावः, भावः इति योज्यते चेत् सम्बन्धो भवति। नाम कोऽर्थः, लक्षणे लक्ष्यतायाः लक्ष्यत्वं सम्बन्धः, लक्ष्ये लक्षणस्य लक्षणता सम्बन्धः इत्यर्थः। अतः लक्ष्यत्वं सम्बन्धः, लक्षणत्वं सम्बन्धः। लक्षणत्वं किं? तत् भावः, भावप्रत्ययः इत्येव खलु उच्यते। अतः लक्ष्यलक्षणयोः अनयोः विद्यमानः एषः सम्बन्धः लक्ष्यलक्षणभावः इत्युच्यते। यथा पिता पुत्रयोः विद्यमानः सम्बन्धः पितापुत्रभावः तथा। नाम कोऽर्थः तत्रापि? पुत्रे पितुः पितृत्वं सम्बन्धः, पितरि पुत्रस्य पुत्रत्वं सम्बन्धः। तत्र तयोः द्वयोः पितृत्वपुत्रत्वयोः धर्मयोः सम्बन्धः, अतः पितापुत्रयोः सम्बन्धः। पितापुत्रयोः वस्तुतः सम्बन्धः कोऽपि नास्ति, सोऽपि कश्चन पृथक् पुरुषः, एषोऽपि अपरः पृथक् पृथक् पुरुषः। तस्य जनिः पुत्रस्य तस्माद् अभवत् इति कृत्वा तस्मिन् पुत्रत्वं धर्मः, एतस्मिन् पितृत्वं धर्मः। पितृत्वपुत्रत्वयोः सम्बन्धो अस्ति, अतः पितापुत्रयोः सम्बन्धः। किं सम्बन्धः? पुत्रत्वं, पुत्रे विद्यमानं पुत्रत्वं पितृत्वनिरूपितं, तस्मिन् पितृत्वं वर्तते चेदेव खलु अत्र पुत्रत्वस्य प्रसक्तिः, अन्यथा तु नास्ति। एतस्मिन् पितृत्वम् अस्ति चेदेव खलु एतस्य पुत्रत्वस्य प्रसक्तिः, एतस्य पुत्रत्वम् अस्ति चेदेव खलु अस्य अस्य पितृत्वस्य प्रसक्तिः। अन्यथा पितापुत्रभावः, पितापुत्रयोः कोऽपि सम्बन्धो नास्ति। गुरौ गुरुत्वमस्ति, शिष्ये शिष्यत्वमस्ति चेदेव शिष्यपुत्र गुरुशिष्ययोः सम्बन्धः। नाम तद्गतधर्मयोः सम्बन्धात् धर्मिणि सम्बन्धः, धर्मिणोः साक्षात् सम्बन्धः एव नास्ति, धर्मिणोः इत्युक्त्या एव तयोः सम्बन्धः। उभावपि धर्मिणौ, नाम कोऽर्थः? उभयोर्मध्ये कश्चन धर्मः अस्ति, तौ धर्मौ सम्बद्धौ, अतः धर्मिणौ सम्बद्धौ। अन्यथा धर्मिणोः कश्चन सम्बन्धः एव नास्ति, पृथक् पृथक् एण्टिटि, उभयमपि पृथक् पृथक्। मेरा और आपका क्या संबंध है, ऐसा पूछते हैं। मैं आपका पिता हूं, तब आया संबंध, अन्यथा संबंध हो नास्ति। अहम
तव गुरुः इति यदा भवति तदानीमेव सम्बन्धः अन्यथा सम्बन्धः एव नास्ति अतः सम्बन्ध आधारितः एव धर्मिणोः कश्चन सम्बन्धः अतः धर्मौ द्वौ तौ परस्परं निरूपितौ एतत् पुत्रत्वं एतन्निष्ठपितृत्वनिरूपितम् एतत् पितृत्वं एतन्निष्ठपुत्रत्वनिरूपितम् अतः अतः पितापुत्रयोः सम्बन्धः अतः निरूपितत्वं पितृत्वपुत्रत्वयोः धर्मयोः सम्बन्धः एवं चेत् पुत्रनिष्ठ पुत्रत्वनिरूपित पितृत्वाश्रयः पिता पितृनिष्ठ पितृत्वनिरूपित पुत्रत्वाश्रयः पिता पुत्रः तो यहाँ एक संदेह आ सकता है अत्र पुत्रत्वं पितृत्वमस्ति पितरि पुत्रे पुत्रत्वमस्ति तर्हि एतत् पितृत्वस्य एवञ्च पुत्रस्य कोऽपि सम्बन्धो नास्ति वा इति चेत् अस्ति परन्तु पुत्रत्वद्वारा साक्षात् सम्बन्धः कोऽपि नास्ति साक्षात् सम्बन्धः पितृत्वपुत्रत्वयोः एव अनयोरस्ति इति कृत्वा तत्र सम्बन्धः पिता पुत्रयोः सम्बन्धः अस्ति इति कृत्वा पिता महेन सह पौत्रस्य सम्बन्धः अन्यथा को सम्बन्धः पित्रा सह सम्बन्धो अस्ति इति कृत्वा एव पित्रा सह समुत्पन्नानां सहोदरीणां सह कश्चन सम्बन्धः अन्यथा कः सम्बन्धः अतः द्वारिकः सम्बन्धः सद्वारः सम्बन्धः एवमत्रापि पितृनिष्ठपितृत्वं पुत्रेण सह सम्बद्धं परन्तु पितृनिरूपितत्व पितृनिरूपितपुत्रत्वाश्रयत्वसम्बन्धेन नाम कोऽर्थः एषः पुत्रः अस्य पितृत्वस्य निरूपकः एतन्निरूपितमेतत् पुत्रत्वनिरूपितं पितृत्वं परन्तु पुत्रनिरूपकं पितृत्वं अथवा पितृत्वं पितृत्वनिरूपकं पुत्रत्वम् अत्र पितृत्वमस्ति चेदेव खलु अत्र पुत्रत्वस्य प्रसक्तिः अतः पुत्रत्वं पितृत्वनिरूपितम् पुत्रत्वं पितृनिष्ठपितृत्वनिरूपितं पितृत्वनिरूपकः पुत्रः अयं पिता इति निरूपयितुं कः साधनभूतः इति चेत् सः पुत्रः वै न ये मेरा निरूपकः है मेरा जनकत्व का निरूपकः है कः सः पुत्रः अतः पुत्र पितृत्वस्य पुत्रेण सह निरूपकत्वं सम्बन्धः एवमेव पुत्रत्वस्य पित्रा सह निरूपकत्वं सम्बन्धः एवञ्च पितृनिष्ठ पितृत्व निरूपकः पुत्रः पुत्रनिष्ठ पुत्रत्व निरूपकः पिता कितने भी कहाँ भी हो ये चार के अंदर ही आना चाहिए इसलिए क्या बोलना पिता पुत्रयोः कः सम्बन्धः इति चेत् पुत्रनिष्ठ पुत्रत्व निरूपित पितृत्व आश्रयत्वं सम्बन्धः पितृनिष्ठ पितृत्व निरूपित पुत्रत्व आश्रयत्वं सम्बन्धः इतना पूरा संबंध में डाल दिए तो वो इन दोनों का संबंध हो गया एष एव अंशः पिता पुत्र भावः इति शब्देन उक्तः एष एव अंशः गुरु शिष्य भावः इति शब्देन प्रोक्ता भावशब्दः एतावदर्थं ब्रूते सम्बन्धः एवं
लक्ष्य लक्षणयोः अनयोः प्रमाकरणत्वं एवञ्च प्रमाणं प्रमाणं लक्ष्यं प्रमाकरणत्वं लक्षणं लक्षणे लक्षणता लक्ष्ये लक्ष्यता लक्ष्यत्व लक्षणत्वयोः सम्बन्धः लक्षणत्वं लक्ष्यनिष्ठ लक्ष्यता निरूपितं लक्षणत्वं लक्ष्यत्वं लक्ष्यनिष्ठ लक्षणनिष्ठ लक्षणता निरूपितं लक्षणं इति लक्षणं लक्ष्यं केते लक्षणं प्रमाकरणं एतद् लक्षणं प्रमाकरणत्वं लक्षणं प्रमालक्ष्यम् एवञ्च लक्ष्ये लक्षणनिष्ठलक्षणता निरूपितत्वं सम्बन्धः अथवा तस्मात् निरूपकत्वं सम्बन्धः नाम कोऽर्थः लक्षणस्य लक्ष्यतायां निरूपकत्वं सम्बन्धः लक्षणस्य लक्षणे लक्ष्यतायाः निरूपकत्वं सम्बन्धः अन्ततो गत्वा अनयोः सह कः सम्बन्धः इति चेत् लक्ष्यनिष्ठलक्षतानिरूपितलक्षणत्वाश्रयत्वं सम्बन्धः लक्षणनिष्ठलक्षतानिरूपित लक्षणतानिरूपितलक्ष्यत्वाश्रयत्वं सम्बन्धः यथा भूतले घटः अस्ति चेत् घटभूतलयोः आश्रयत्वं सम्बन्धः तदाश्रयत्वं कीदृशम् इति चेत् आधाराधेयभावरूपम् आधारः भूतलम् आधेयः घटः आधेये घटे आधार आधेयता अस्ति आधारे भूतले आधारता अस्ति आधारत्व आधेयत्वयोः निरूपितत्वं सम्बन्धः अतः भूतलनिष्ठ आधारता निरूपित आधेयत्वाश्रयः घटः घटनिष्ठ आधेयता निरूपित आधारताश्रयः भूतलम् ये आश्रयत्वं कीदृशम् इति चेत् एतादृशम् एवं रूपेण प्रत्येकस्मिन्नपि स्थले विना सम्बन्धः कोऽपि न भवितुमर्हति स च सम्बन्धः तद्गतधर्मयोः एव एवं लक्ष्यलक्षणभावः अनयोः सम्बन्धः तर्हि प्रमायाः लक्षणम् इत्युक्तं प्रमाणस्य लक्षणमित्युक्तं प्रमाकरणत्वं प्रमाणं प्रमाकरणं तर्हि का नाम प्रमा प्रमायाः परिज्ञानं भवति चेदेव खलु प्रमाकरणं किमिति अवगन्तुं शक्नुमः तो प्रमा एवञ्च करणम् इति अनयोः द्वयोर्मध्ये किन्नाम प्रमात्वं किन्नाम करणत्वम् उभयमपि अधिगन्तव्यम् अतः वक्ति प्रमा नाम यथावस्थितव्यवहारानुगुणज्ञानं प्रमा च ज्ञानं किं ज्ञानं यथार्थं ज्ञानं यथार्थं ज्ञानम् इत्यस्यैव अत्र अन्यथा निरूपणं कुर्वन्ति यथा वर्तते तथैव विषयग्रहणं भवेत् यथा वर्तते तथैव इति चेत् कोऽर्थः तद्वति तत्प्रकारकः अनुभवः इत्येव अर्थः तद्घटत्ववच्चेत् घटत्ववत्त्वेन रूपेणैव ज्ञानं भवेत् तदानीं तद् सः यथार्थः है न अतः यथा अवस्थितम् अवस्थितं नाम विद्यमानम् इत्यर्थः यथा अवस्थितं तथैव तस्य व्यवहारः भवेत् वर्तते रजतं शुक्तिः इति व्यवहारः भवति चेत् अयथावस्थितव्यवहारः रजतमस्ति तर्हि रजतम् इत्येव व्यवहारः भवति चेत् कदा व्यवहारः भवति तत्र रजतं पतितम् आनया इति वक्ति स च आनयति वस्तुतः रजतमेव तदानीं यथावस्थितव्यवहारः वर्तते शुक्तिः रजतमानया इति वक्ति आनयति पश्यति शुक्तिः तर्हि यत् ज्ञानम् उत्पन्नं तत् यथा अवस्थितं न प्रत्युत अयथा अवस्थितम् अतः अयथावस्थितज्ञानं भ्रमः
यथावस्थित ज्ञानम प्रमा यथावस्थितम तथैव व्यवहारः अपि भवेत् ज्ञानम अपि भवेत् कदाचित व्यवहारः अन्यथा भवति ज्ञानम अन्यथा भवति हम जानते हैं उसको भ्रम में पड़ाना तब व्यवहार अन्यथा चलेगा बच्चे को मैं तो जानता हूँ उसको बोलता हूँ उसको भ्रम में पड़ाने के लिए बाद में वो लेके आएगा वो समझ लेगा मेरा काम हो गया उनको जो यथार्थ ज्ञान करवाना हो गया परंतु मदा मया कृतः व्यवहारः यथा वस्तते तथा नास्ति व्यवहारः अन्यथा ज्ञानम अन्यथा अतः यथा अवस्थितं तथैव व्यवहारः तथैव ज्ञानं यत्र भवति तत् ज्ञानं यथावस्थित व्यवहार अनुगुण ज्ञानं तज्ज्ञानं प्रमा इदानीं प्रमा अत्र लक्ष्यं यथावस्थित व्यवहार अनुगुण ज्ञानत्वं लक्षणं कस्य लक्षणं प्रमायाः लक्षणं अतः प्रमा यथावस्थित व्यवहार अनुगुणत्व गुणज्ञानत्व रूप लक्षणं अनयोः द्वयोः अपि पुनः लक्ष्य लक्षण भावः संबंधः तदेव प्रमा लक्षणं लक्ष्यं यथावस्थित व्यवहार अनुगुण ज्ञानत्वं लक्षणं लक्ष्य लक्षण भाव परिज्ञानं भवेदिति कृत्वैव उभयत्र प्रमाण लक्षणे एवञ्च प्रमालक्षणे इति उभयत्रापि अस्मत्कृते इदं लक्षणम् इदं लक्ष्यम् इत्येवं रूपेण पृथक् शब्दतः उपपाद्य प्रदर्शयति ग्रन्थकारः किमर्थं यथावस्थितव्यवहारानुगुणत्वं व्यवहारानुगुणज्ञानत्वं प्रमायाः लक्षणमिति वक्तव्यम् केवलं ज्ञानत्वं प्रमा इति वदन्तु नाम यते ज्ञानत्वं भ्रमेपि अस्ति यथावस्थितव्यवहारानुगुणज्ञानेपि अस्ति यदि ज्ञानत्वं मात्रं लक्षणमुच्यते तदानीं भ्रमे अतिव्याप्तिः सत्यं खलु अतः ज्ञानं प्रमेत्युक्ते शुक्तिकायामिदं रजतम् इति ज्ञाने शुक्तिकायां इदं रजतम् इति ज्ञानं नाम भ्रमज्ञानं शुक्तिं दृष्ट्वा इदं रजतमिति परिज्ञानं तत्रापि ज्ञानत्वमस्ति तर्हि तद् ज्ञानं भ्रम वा प्रमा वा यत् न अतः प्रमालक्षणस्य ज्ञानत्वं प्रमायाः लक्षणमित्युक्ते अतिव्याप्तिः अत उक्तं व्यवहारानुगुणमिति यथा व्यवहारः तथैव ज्ञानं भवेत् रजते रजतमिति व्यवहारः भवति अतः रजतम् इत्येव ज्ञानं भवेत् इदं रजतम् इति यदा ज्ञानं भवति व्यवहार अनुगुणं व्यवहारं व्यवहारः रजतं दृष्ट्वा इदं रजतम् इत्यस्ति अत्रापि तादृशव्यवहार अनुगुणज्ञानं भवति चेत् तत् प्रमा अत्र तु शुक्तिकायाम् इदं रजतमिति ज्ञाने व्यवहार अनुगुणज्ञानं नास्ति प्रत्युत व्यवहार अननुगुणज्ञानं वर्तते व्यवहारात् विरुद्धं ज्ञानम् अतः तत्र अस्य लक्षणस्य अतिव्याप्तिः नास्ति तत्र ज्ञानत्वम् अस्ति चेदपि व्यवहारानुगुणत्वं नास्ति इति कृत्वा नातिव्याप्तिः अत उक्तं व्यवहारानुगुण इति एवमपि तत्रैव अतिव्याप्तिः व्यवहारानुगुणत्वे सति ज्ञानत्वं खलु शुक्तिं दृष्ट्वा अत्रापि रजतमिति व्यवहारः कृतः पुनः अत्रापि ज्ञानं शुक्तिं दृष्ट्वा रजतमित्येव भवति भवति वा न वा अतः इदं शुक्तिं दृष्ट्वा इदं रजतम् इत्याकारकं यत् ज्ञानम् उत्पन्नं तस्मिन् ज्ञाने एव तस्मिन् तत्रैव ज्ञानत्वमस्ति व्यवहारानुगुणत्वम् अपेक्षितं खलु व्यवहारानुगुणत्वमपि अस्ति क्योंकि पहले यह ज्ञान उत्पन्न हुआ वो ज्ञान भी व्यवहार उस व्यवहार वहाँ भी व्यवहार शुक्तिं दृष्ट्वा रजतमित्येव अभवत् व्यवहारानुगुणं खलु भवितव्यम् आपको भी भ्रम आया मुझे भी भ्रम आया
इदानीमत्र व्यवहार इदं रजतमित्येव अभूत् शुक्तिं दृष्ट्वा तदेव ज्ञानमत्रापि भवति पुनः तदानीं व्यवहार अनुगुणत्वे सति ज्ञानत्वं तत्रापि अस्ति भ्रमे अतः पुनः भ्रमलक्षणे तस्यैव लक्षणस्य अतिव्याप्तिः पुनस्तत्रैव अतिव्याप्तिः इति जिज्ञासायां सत्यां परिष्कारं करोति यथावस्थितव्यवहारः व्यवहारः अस्ति परन्तु यो व्यवहारः अत्र उत्पन्नः सः व्यवहारः यथावस्थितव्यवहारः नास्ति प्रत्युत अयथावस्थितव्यवहारः अस्ति तत्र शुक्तिः व्यवहारः भवति रजतमिति अतः अयथावस्थितव्यवहारानुगुणज्ञानत्वस्यैव तत्र सत्त्वात् शुक्तिकायाम् इदं रजतम् इत्याकारकज्ञाने व्यवहारानुगुणज्ञानत्वं वर्तते चेदपि यथावस्थितत्वं नास्ति अयथावस्थितत्वमेव वर्तते इति नातिव्याप्तिः इदं रजतं दृष्ट्वा इदं रजतम् इत्याकारकज्ञाने ज्ञानत्वमपि अस्ति व्यवहारानुगुणत्वमपि अस्ति यथावस्थितत्वमपि अस्ति मनुष्यं दृष्ट्वा मनुष्यम् इति मनुष्यः इति जानाति चेत् तदानीं तत्र ज्ञानत्वमस्ति यथावस्थितत्वमस्ति व्यवहारानुगुणत्वमपि वर्तते इति कृत्वा समन्वयः मनुष्यं दृष्ट्वा मृगः इति यदा जानाति तदानीं तु ज्ञानत्वं वर्तते कदाचित् मृगः इति व्यवहारः अपि स्यात् व्यवहारानुगुणत्वमपि स्यात् परन्तु यथावस्थितत्वं नास्ति तत्र तु मृगत्वं न प्रत्युत मनुष्यत्वं विशेषः अतः यथावस्थितत्वे सति व्यवहारानुगुणत्वे सति ज्ञानत्वं कस्य लक्षणं प्रमायाः लक्षणम् इत्यर्थः देखि अत उक्तं व्यवहारानुगुणमिति एवमपि तत्रैव अतिव्याप्तिः भ्रान्तिदशायाम् इदं रजतम् इति व्यवह्रियमाणत्वात् भ्रान्तिदशायामेव व्यवहारत्वम् इति इत्यर्थः जब तक मालूम नहीं होगा तब तक चांदी नहीं होगी ना कभी भी चांदी की तरह होती वाइट मेटल कुछ दिन तक ऐसा ही चलेगा बाद में समझ में आएगा यानी व्यवहार अनुगुण तो भी आसित ज्ञान तो भी आसित अनंतर ज्ञाए थे कश्चित आगत्य परिचय थी तदानीं यथावस्थित तो नास्ति यथावस्थितपदेन संशय अन्यथा ज्ञान विपरीत ज्ञान व्यावृत्तिः यथावस्थितमिति चेत् कदाचित् संशयेन व्यवहारः भवति चेदपि तत्रापि क्लेशो न भवति तर्हि संशये यथावस्थितत्वं न भवति किं विपरीतज्ञानं तदेव रजतं शुक्तिं दृष्ट्वा रजतमिति वैट् मेटल् दृष्ट्वा रजतमिति ज्ञानं विपरीतज्ञानम् एवम् अन्यथा ज्ञानं तदपि शुक्तिम् अन्यथा भावयति किमिति रजतमिति भावयति अतः यत्र यत्र अन्यथा ज्ञानं भवति विपरीतज्ञानं भवति आहोस्मिति संशयज्ञानं भवति तेषां त्रयाणामपि निवृत्तिः अनेन यथावस्थितपददानेन तस्मिन् लक्षणे योजनेन परिहारो भवति अतः यथावस्थितत्वे सति व्यवहारानुगुणत्वे सति ज्ञानत्वम् इत्येवं रूपेणैव लक्षणं ग्राह्यम् इत्यर्थः संशय अन्यथा ज्ञानविपरीतज्ञानानां निवृत्तिः यथावस्थितपदयोजनेन भवति इति वदन्ति खलु तर्हि को नाम संशयः को नाम विपर्ययः किं नाम अन्यथा ज्ञानं विपर्यय अन्यथा ज्ञानयोर्मध्ये को भेदः इत्येवं रूपेण जिज्ञासायां सत्यां प्रत्येकस्य स्वरूपं भवति संशयो नाम मिथो विरुद्ध अनेकविशेषस्फुरणं संशयः कदाचित्
काष्ठ किमक्तव्यं काष्ठस्य कश्चन पीस् इति वदन्ति खलु तत्पतितं कुत्रचित् स्थापितं सः काष्ठविशेषः कस्माश्चित् वृक्षात् कर्तितः सः कर्तितः कः सः भागः वृक्षवदेव पार्श्वे स्थापितः तत्कर्तिते वृक्षे कुत्रचित् वक्रत्वमस्ति कुत्रचित् कोटलत्वमस्ति तो दूरात् पश्यामः चेत् कदाचित् कश्चन पुरुषः तत्र स्थितः इत्येव आभाति एवं रूपेण कश्चन काष्ठविशेषः वृक्षविशेषः कर्तित्वा कर्तयित्वा तत्र स्थापितः दूरात् पश्यति तत्र ज्ञाने संशयः यतोहि किञ्चित् सञ्चलनं न दृश्यते द्रष्टुं पुरुष इव आभाति कुछ दुकान के सामने पुथड़ी रखे होंगे ना दूरा द्रष्टुं पुरुष एव वस्तुतः पुरुष न यतोहि तत्र कंपनादिकं किमपि नास्ति तो पश्यति दूरात् किमयं पुरुषः उत स्थाणुः तत्र प्रकाशमान्द्यमपि कारणं सायं सप्तवादनसमयः सन्ध्याकालः इदानीम् अन्धकारः समायाति तदानीं प्रकाशस्यापि अल्पता अस्ति तदपि कारणं किमयं स्थाणुः उत पुरुषः धर्मी एकमेव तत्र विद्यमानं तु वस्तु एकमेव वक्रकोटरादिविशिष्टः कश्चन वृक्षकाष्ठविशेषः तस्य ग्रहणे उभयोः धर्मयोः ग्रहणं पुरुषत्वस्थाणुत्वयोः किमयं स्थाणुः उत पुरुषः इति पुरुषत्वस्थाणुत्वयोः धर्मयोः द्वयोः परस्परविरुद्धयोः क्या पुरुषत्व और स्थाणुत्व दोनों एक में हो सकता है क्या माने वो नहीं होगा स्थाणुत्व भवति चेत् पुरुषत्व न भवति पुरुषत्व भवति चेत् स्थाणुत्व न भवति अतः मिथो विरुद्धयोः तयोः द्वयोः धर्मयोः कयोः स्थाणुत्व पुरुषत्वयोः एकस्मिन् धर्मिणि ग्रहणं स एव संशयः किमयं स्थाणुत्वविशिष्टः आहोस्वित् पुरुषत्वविशिष्टः इति संशयः स एव संशयः स्थाणुर्वा पुरुषो वा इति संशयः तदेव उक्तमस्ति धर्मिग्रहणे मिथो विरुद्ध अनेकविशेषः एकः भवितुमर्हति द्वौ भवितुमर्हतः त्रयः अपि भवितुमर्हन्ति किमयं स्थाणुः पुरुषः आहोस्वित् मर्कटः एवमपि अतः आहोस्वित् वृक्षः वनप्रान्तः वृक्षः भवितुमर्हति कदाचित् वृक्षः इति चेत् क्या बोलते हैं डीर नहीं अरण नहीं रीच रीच बालू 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 सोपि भवितुमर्हति अतः तदानीं मिथो विरुद्ध एकस्मरणं तु न भवितुमर्हति मिथो विरुद्ध अनेक इत्युक्तं न एकः अनेकः परस्परविरुद्ध धर्मद्वयग्रहणमपि भवितुमर्हति द्वौ धर्म द्वयोः धर्मयोः ग्रहणम् अथवा धर्मद्वयापेक्षया अधिकं भवितुमर्हति धर्मत्रयस्य ग्रहणं धर्मचतुष्टयस्य एवं रूपेण मिथो विरुद्ध अनेकविशेषस्फुरणम् अनेकानां विशेषाणां विभिन्नानां धर्माणां ग्रहणम् इत्यर्थः स एव संशयः जयशिष्य